श्रीनारायण स्तोत्रम्। नारायणो यो नरभोजलायो नारायणो ज्ञाननिवर्धनेन नारायणो अन्तर्मनेन पुंसां तमादिनारायण देवमीडे पुराणवर्णः पुरुषोत्तमस्य पुराणमन्त्रः पुरुषः पुराणः दद्धारयोऽसो परिपूर्णरूपस्तमादिनारायण देवमीडे मन्त्रात्मको मन्त्रगुणे सुतो यो यः सर्वमन्त्रान् प्रददो मुनिभ्यः मन्त्रादिदेवोऽखिलमन्त्रगम्यात् तस्मादिनारायण देवमीडे निःश्वासभूता निगमालिरस्य प्रश्वासरूपागमपङ्क्तिरिद्धा समस्तशास्त्राणि च यस्य वाचस्तमादिनारायण देवमीडे यस्याष्टवर्णम् अनुराजमेकं समाशितं संसितिपार्यमेति विधेर्विधानं न ह्यत्र किञ्चित् तमादिनारायण देवमीडे यो वासुदेवः खलु वामदेवो यो देवदेवः प्रथमं ततोऽभूत् पाशद्वादस्य च वक्षसश्च तमादिनारायण देवमीडे शेषाय देवाय विशेषभर्त्रे अशेषमन्त्रान् प्रददोषशेषान् निःशेषतः क्लेशनिवर्तयेषो तमादिनारायण देवमीडे गुरुर्गुरूणां ऋषभो ऋषीणां यों देवदेवः खलु देवतानां यश्चेश्वराणां परमेश्वरोऽसो तमादिनारायण देवमीडे इति नारायणस्तोत्रं भणितं त्रिपुरारिणा पठनात् श्रवणात् सद्यो हिद्यां शुद्धिं प्रयच्छति।